प्रणमय शीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमय शीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमय शीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमय शीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमय शीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः
प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः
प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः
प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टिम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टिम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टिम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टिम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टिम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः
प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः
प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः
प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्टोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्टोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्टोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्टोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्टोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः
प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये
प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमय शीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमय शीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमय शीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमय शीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः
प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः
प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः
प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टिम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टिम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टिम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टिम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टिम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः
प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्टोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टिम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्टोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टिम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्टोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टिम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्टोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टिम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्टोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टिम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः
प्रणमय शीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमय शीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमय शीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमय शीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमय शीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः
प्रणमय शीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमय शीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमय शीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमय शीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमय शीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः
प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः
प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः
प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्टोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्टोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्टोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्टोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्टोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः
प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः
प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वाय समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः
प्रणमय शीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्टोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमय शीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्टोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमय शीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्टोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमय शीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्टोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमय शीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्रमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्टोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः
प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः प्रणमयशीर्षादेवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यः आयुकामार्थसिद्धये प्रथमं वक्रतुण्ड च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकं लम्बोदरं पञ्चमं च षष्ठमं विक्टमेव च सप्तमं विघ्नराजेन्द्रं तु वर्णतथाष्टकं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपति द्वादशं तु गजाननं द्वादशेतानि नामानि त्रिसादयः पठे नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिं जपेत गणपतिष्ठोत्तम षड्विमासे फलं लभेत संवत्सरेण सिद्धि च लभते नात्र संशय एष्टेम्बो ब्रह्मणेशः लिखित्वा समर्पयेत् तस्या विद्या भवेत् सर्वा गणेशस्य प्रसादतः